श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कण्णायाम अवलिप्तारौद्राणभूरूपाः पयो दिव्यन्तरिक्षे पयो पयस्वती प्रदिशा संस्तुमयं विश्वाकया स्नानं करो आकारे जिष्णो रसवतीयावारिणा तोरविनो मुखाकर रणआय गृहीतारिखतो ॐ भूर्भुवः नदीस्नानं समर्पयामि नदीस्नानान्ते शुद्धोदकाचनीयं जलं समर्पयामि ॐ शुद्धबालः सर्वशुद्धबालः मणिमस्तश्विनः शुद्धो दक्षिणानान्तेः घृतिस्नानं ॐ घृतं मिमिक्षे घृतमस्य योनिघृते घृतमस्यधाम अनुभवधमादय शवः घृतमक्षियं ॐ भूर्भुवः घृतिस्नानं समर्पयामि घृतिस्नानान्ते शुद्धोदकाचनीयं